सर्वाभीष्ट सर्वकार्यानुकूलत्वदा सिद्ध्यर्थो अंतरो కూడా చెప్పండమ్మా మమ సహ కుటుంబానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్య అభివృద్ధ్యర్థో सर्वेषां यजमानानां भक्तजनानां सर्वाभीष्ट सर्वकार्यानुकूलत्वदा सिद्ध्यर्थो जगद्रक्षणार्थो जगत्कल्याणसिद्ध्यर्थो श्री भ्रमराम्बा मल्लिकार्जुन शांति कल्याणोत्सवाख्यं कर्म करिष्ये। कारो निर्विघ्न महागणपति पूजा करिष्ये गणानां गणपति कुम्भवामहे कविं कवीनां पुमश्रवस्तमो महागणपति मावाहयामि स्थापयामि पूजयामि असुरे देवनस्मासु चक्षुः पुनः प्राणमिहनो देहे भोगो ज्योत्स्येव सौर्यं चरन्तमनुप्या वक्रतुंड महाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा महागणपतये नमः ध्यायामि आवाहयामि नवरत्नखचित हेमसिंहासनो पादयोः आद्योः यज्ञोपवेतं परमं पवित्रं प्रजापतेर्यत्सहजं पुनस्तादतो आयुष्यमग्र्यं प्रथमं च शुभ्रो यज्ञोपवेतं परमस्तु तेजः यज्ञोपवेतात्मक्षतां समर्पयामि गन्धद्वारान् दुराधर्षान् नित्यपुष्टाङ्गरीषीम् श्रीमहागणाधिपतये नमः श्रीगन्धान् धारयामि गाणसमुद्रस्य प्रभाय मे अलङ्करणार्थाक्षराणि समर्पयामि ॐ सुमुखाय नमः कपिलाय नमः ॐ लम्बोदराय नमः ॐ विघ्नराजाय नमः ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ गजाननाय नमः ॐ शूर्पकर्णाय नमः ॐ स्कन्दपूर्वजाय नमः ॐ सर्वसिद्धिप्रदायकाय नमः महागणपतये नमः षोडशनाम पूजां समर्पयामि भगवताय नमः दीपं दर्शयामि अवसरार्थो औषधपरान् निवेदयामि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा मध्ये पानीयं समर्पयामि अमृतविधानस्य उत्तर आपोजनं समर्पयामि हस्तो प्रक्षालयामि पादौ प्रक्षालयामि शुद्ध आचमनं समर्पयामि ताम्बूलं महागणपतये नमः ताम्बूलं समर्पयामि ताम्बूलचर्पणानन्तरं शुद्ध आचमनं समर्पयामि ॐ नमो व्रतपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तुलम्बोधराय एकदन्ताय शिवसुताय श्रीवरदमूर्तये नमो नमः नीराजनं दर्शयामि नमः पार्वती सुतये हर हर महादेव
सर्पकर्णो हेरम्बस्कन्दपूर्वजः विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि वक्रतुण्डमहागणपतिदेवताभ्यो नमः सुवर्णदिव्यमण्डलपुष्पो समर्पयामि सर्वोपचारपूजान् समर्पयामि अनेन पूजया च षोडशोपचारपूजया च यथास्ति षोडशोपचारपूजया च भगवान् सर्वाभ्यः सर्वो श्री वक्रतुण्डवल्लभ महागणपतिदेवता सुप्रीनाथो एतत्परं परमेश्वरार्पणमस्तु पूर्वोक्तये मङ्गलविशेषविशिष्टायां शोभात्यर्थौ श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थौ पूर्वसङ्कल्पितप्रकारेण जगद्रक्षणार्थौ जगत्कल्याणसिद्ध्यर्थौ श्रीभ्रमराम्बामल्लिकार्जुनशान्तिकल्याणोत्सवाङ्गत्वेन कर्मणः पुण्याहं वाचयिष्ये मे वरस्वदेहमद्याचूडया अस्मिन् कलशे ब्रह्माणमावाहयामि ओम वास्तुपुरुषमावाहयामि ओम वास्तुपुरुषमावाहयामि ओम वास्तुपुरुषमावाहयामि वास्तुपुरुषमावाहयामि स्थापयामि पूजयामि ओम पुण्यान्ते धमायस्तु शिवाः वसन्तु सौ मनस्यमस्तु अक्षञ्जास्तु पुण्यान्ते धमायस्तु शिवाः वसन्तु सौ मनस्यमस्तु अक्षञ्जास्तु पुण्यान्ते धमायस्तु शिवाः वसन्तु सौ मनस्यमस्तु अर्चत प्रार्चत पुण्यमेधासो अर्चत अर्चत प्रार्चत अक्षता पान्तु परायणे दोर्वाहारोन्तु पुष्पणे हसाश्च मण्डले गाढसमुद्रस्य गृहाय मे स्वस्ये समस्तः प्रजापति प्रियता गोशान्तिरस्तु यं कृत्वा सर्ववेदयज्ञक्रिया गणकर्मारम्भा शुभा शोभना प्रवर्तन्ते वाच्यताम् भद्रं पश्येमाक्षभिर्यजत्राः यसेम देवहितो यदायुः द्रुणोदा वेरवते विष्णुनो द्रुणोदारा आसदे दीर्घमायुः सवेता सुवस सर्वदा आगमस्मितानो रासतान् दीर्घमायुः भागं देवेभ्यो विदधाज्ञायग्मचन्द्रमा आस्तिरति दीर्घमायुः यस्वा हृदाकीर्णामन्यमानार्ज्यं मध्योजो हवेमे यस्मै त्वगो सुकृते जातवेदो लोकमज्ञे कृणवस्योनो सन्त्वा सिञ्चामेजुषा प्रजामायुद्धनं च किञ्चित् किञ्चिदोलकन्ननेति समाहितमनसस्मः प्रसीदन्तु भवन्तः प्रसन्नाः स्मः అందరూ చెప్పండమ్మా శాంతిరస్తు పుష్టిరస్తు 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 వృద్ధిరస్తు వృద్ధిరస్తు అవిఘ్నమస్తు అవిఘ్నమస్తు ఆయుష్యమస్తు ఆయుష్యమస్తు ఆరోగ్యమస్తు ఆరోగ్యమస్తు స్వస్తి శివం కర్మాస్తు కర్మాస్తు కర్మ సమృద్ధిరస్తు కర్మ సమృద్ధిరస్తు పుత్ర సమృద్ధిరస్తు పుత్ర సమృద్ధిరస్తు వేద సమృద్ధిరస్తు వేద సమృద్ధిరస్తు శాస్త్ర సమృద్ధిరస్తు శాస్త్ర సమృద్ధిరస్తు మమ గృహే ధనధాన్య సమృద్ధిరస్తు సమృద్ధిరస్తు ఈశాన్యాం బహిర్దేశే అరిష్టనసనమస్తు యత్పాపం తద్విజయతమస్తు
नैऋति देशे सिंचे शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु कीटयः उत्तरोत्तरमहरहरभवध्यस्तु अग्निपुरोगा विश्वे देवाश्च प्रियन्ताम् अग्निपुरोगा श्रीविष्णुपुरोगा ब्रह्मच ब्राह्मणाश्च प्रियन्ताम् ब्रह्मा विष्णु महेश्वरश्च श्रद्धा में देव प्रीतम प्रीतम भगवान नारायण प्रीतम भगवान स्वामी महासेना उद्गादेव जगने सामगाय से ब्रह्म भक्ति वसवने कुतकोसि सर्वदोनस्य गुणे भद्रमावदा विष्णुदोनस्य गुणे पुण्यमावदा पुण्य नक्षत्रं तत्पर्कुर्वेदों यशो अथ नक्षत्रं नैते यत्र निखन्यम् अस्येदो पुण्याः एव कुरुते यान् एव देव नक्षत्राणि पुण्याः एव कुरुते ओं पुण्याः भवन्तो प्रभवन्तो ओं पुण्याः पुण्याः स्वस्तये वायुः पुरोमहे सोमो स्वस्ति होस्य अस्पतिः बृहत्पयो सर्वगणो स्वस्ते स्वस्त्यात्यातो स्वस्त्यावदने प्रीति स्वस्तुत्य स्वस्तुत्य स्वस्ति न पूषा विश्ववेदाः स्वस्ति न बृहस्पतिर्दधातु चतुस्रो देवी रजस्रविष्ठाः संवत्सरेण अमृतज्ञ स्वस्ति అందరూ కూడా చెప్పండమ్మా మహ్యో సహ కుటుంబాయ వృద్ధి కర్మణే అభ్యుదయ కర్మణే మహాజనాలో నమః పూర్వాణాయ ఆశీర్వచనం క్షమాణాయ ఆయుష్మతే స్వస్తి భవంతః భవంతు ఆయుష్మతే స్వస్తి భవంతు భవంతు స్వస్తి అధ్యావస్తో సూర్యభవచమారామత్రో यशोनवक्तुं मधुवस्वन्तरा भूतांशो अस्यष्टुराकामप्राः सर्वामुद्धिमुद्ध्रियामिति तन्महे देशेऽवस्तान् छन्दो विमुच्यतोऽक्षरैः सर्वामुद्धिमुद्ध्रोत् सर्वामुद्ध्यमाद्ध्रोति य एवं वेद अर्ध्यास्महव्येन नमसो वसद्याः अनुराधान् हविषावर्धयन्तः त्रीणि देवानाम् उद्धारेण शताकोसित्रेण समनान् त्रयीर्मे लोकाः अर्घ्यं भवन्तो भवन्तो अर्घ्यदावध्यस्तमर्थे पुण्याः वाचन समृद्धिरस्तु वर्षशत सम्पूर्णमस्तु सर्वेषां गोत्राणाम् अभिवृद्धिरस्तु परशिव गोत्राभिवृद्धिरस्तु शान्तिः पुष्टिस्तुष्टिश्चास्तु शुभगो शुभमस्तु पुनः अपि गोब्राह्मणेभ्यः शुभं भवतु सर्वसम्पदस्तु येतेभ्यो ब्राह्मणेभ्यो नानागोत्रेभ्यो नानानामभ्यः स्वस्ति पुण्याः वाचन मंत्र जप दक्षिणां मनसोत्साह परिमित हिरण्यगुभ्यमहं संप्रददे नमः नमस्तोष्पतिः यस्वेमहे प्रतिदन्नो जुषस्पसन्नये द्विपदे संजुष्पदे अवह क्षेमोदयोगे वर्णो योगिपात स्वस्ति विस्सदानः शोभागो शोभो शोभागो शोभो शोभागो शोभो पूर्वोक्त एवं गुण विशेषण
विशिष्टायां शुभतिथौ श्री परमेश्वर मुक्तिस्या श्री परमेश्वर प्रीत्यर्थो पूर्व संकल्पित प्रकारेण जगत् रक्षणार्थो जगत् कल्याण सिद्ध्यर्थो श्री भ्रमरांबा मल्लिकार्जुन शांति कल्याणोत्सवाख्यो कर्म करिष्ये अनुभवमिति शाकुनादि मंत्रानुवाचयन्नो अनुभवं परे वादं परिक्षपम् अनुभूतं परिहोतगो शकुनेर्यदशाकुनो आरात्ते निरस्मारात् परशुरस्तुते नमः शकृत्सदे रुद्राय नमो रुद्राय शकृत्सदे उत्थातेव सतुने सामगायसि ब्रह्मपुत्र इव सवनेषु सिमोषसि सर्वतो ओनस्सुकुने पुण्यमावदा स्वामिनः औद्वाहिकाङ्गभूतो स्वामिनः पादौ प्रक्षाल्य आचम्य स्वामिनः पादौ प्रक्षाल्य go to the wall and check directly. Beautiful. आजम्या ओम के राचामेतो स्वाहा स्वाहा आद्यपरे मुद्या सर्वस्याय सव्यं मानं पादो प्रोक्षते तत्क्षते नासिके स्वरे हृदयमाभ्या अध अपवपस्नुसेतो औद्वाहिकांगभूतो जगत् रक्षणार्थो जगत् कल्याण सिद्ध्यर्थो अंदरू కూడా ఈ మాట అంటున్నప్పుడు లోక కళ్యాణార్థం అనుకోండమ్మా जगत् रक्षणार्थो लोक कल्याणार्थो श्री भ्रमरांबा मल्लिकार्जुन शांति कल्याणोत्सवांगत्वेन कर्मादौ रक्षार्थो रक्षाबंधनञ्च करिष्ये ओम रक्षाबंधनाधिष्ठान देवताभ्यो महारं प्रति तत्त्वात्मने गन्धं परिकल्पयामि हम आकाश तत्त्वात्मने पुष्पं परिकल्पयामि यं वायु तत्त्वात्मने धूपं परिकल्पयामि रं तेजस् तत्त्वात्मने दीपं परिकल्पयामि धूपदीपानन्तरं शुद्ध आचमनं परिकल्पयामि अमृत नैवेद्यो रक्षाबंधनाधिष्ठान देवताभ्यो नमः अवसरार्थो अमृतोपहार फलान् निवेदयामि ओम प्राणाय स्वाहा ओम वाणाय स्वाहा ओम जलाय स्वाहा ओम धनाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा मध्ये मध्ये पानीयं समर्पयामि मुदावदानं चुनावदानं पादोक्षराय शुद्धा आचमनं समर्पयामि संसर्वतत्पात्रे ताम्बूलादि सर्वोपचार पूजां परिकल्पयामि अनेन नित्याय पूजाय भगवान् सर्वाभ्यासमो श्री भ्रमरांबा मल्लिकार्जुन सुप्रीणातु एतत् परं परमेश्वरार्पणमस्तु विश्वेत्तात इति विधिवत् रक्षाबन्धनं च कुर्यात् उत्तिष्ठ विश्वेत्तात इति विधिवत् रक्षाबन्धनं च कुर्यात् भजन्त्रियो ओम विश्वेत्ताते सवनेषु प्रवास्याय जगत्थभगवन्नन्दसम्पदे रक्षाबंधन मुहूर्तः सुमुहूर्तमस्तु पूर्व संकल्पित प्रकारेण औद्वाहिकांगभूतो जगत् रक्षणार्थो जगत् कल्याण सिद्ध्यर्थो श्री भ्रमरांबा मल्लिकार्जुन शांति कल्याण उत्सव अंगभूतो श्वेशुर दत्त द्वितीय यज्ञोपवीत धारणो करिष्ये यज्ञोपवीत लंपुली दत्तात्मने यज्ञोपवीत अधिष्ठान देवताभ्यो नमः गन्धं प्रकल्पयामि हम आकाश तत्त्वात्मने यं वायु तत्त्वात्मने धूपं प्रकल्पयामि यं तेज तत्त्वात्मने दीपं प्रकल्पयामि धूपदीपानन्तरं प्रकल्पयामि नैवेद्यो ताम्बूलादि सर्वोपचार पूजानि परिकल्पयामि अवसरार्थो मृतोपहार फलान् निवेदय इनको पंडु पिट्टावा इनको पंडु संसर्वतत्त्वात्मने ताम्बूलादि सर्वोपचार पूजां परिकल्पयामि अनेन नित्याय पूजाय भगवान् सर्वाभ्यासमो श्री
भ्रमरा यज्ञोपवीताधिष्ठान देवता सुप्रीणातु एतत् फलं परमेश्वरार्पणमस्तु जगद्रक्षणार्थं जगत्कल्याणसिद्ध्यर्थं श्री भ्रमराम्बा मल्लिकार्जुन शान्ति कल्याण उत्सवाङ्गभूतो श्वेशुरदत्त द्वितीययज्ञोपवीतधारणं कुर्यात् శ్వేశురదత్తం అంటే మామగారి చేతుల మీదుగా వివాహం చేసుకోవడం కోసమని రెండో యజ్ఞోపవీతానికి స్నాతకంలో